पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधचोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः अधक्षमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गतव्ययै यस्मिन् गता न निवर्तन्ति भूयः तमेव साध्यं पुरुषं प्रपद्ये यतः प्रवृत्तिप्रसृता पुराणी निर्माणमोहोजितसङ्गदोषा आध्यात्मनित्या विमुक्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययन्तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्कामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रै चक्षुस्पर्शनै च रसनं घ्राणमेव च अधिष्ठाय मनस्सायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि ज्ञानं वा गुणीकृतं विज्ञानं वा गुणीकृतं विमूढानानुपश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्तात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्युन्मामकम् घामस्व च भूतानि धारयाम्यहमोजसा उष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्त अचामन्यं चतुर्विधम् सर्वस्य चाहृदि सन्निविष्णो मदस्मृताज्ञानमोपहन्नयं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेद जगदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमपुरुषस्तन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्त्य व्ययीश्वरः यस्मादक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोको वेदे च त्रिविधः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं न सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदि श्री भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम 15ोऽध्यायः। ॐ श्रीकृष्णार्पणम्।